ऐन्द्रस्येव शरासनस्य दधति मध्ये ललाडं प्रभां शौक्लीं कान्तिमनुष्णगोरिव शिरस्यादन्वति सर्वत एषासौ त्रिपुरा हृदि द्युतिरिवोष्णांशो सदा स्थिता छिन्द्याद्व सहसा पदैस्त्रिभिरघं ज्योतिर्मयी वाङ्मयी या मात्रा त्रपुसी लता तनुलसत्तन्दुधिति स्पर्धिनी वाग्बीजे प्रथमे स्थिता तव सदा तां मन्महे ते वयं शक्तिः कुण्डलिनीति विश्वजनन व्यापारबद्धोद्यमां ज्ञात्वेत्थं न पुनः स्पृशन्ति जननी गर्भेर्भकत्वं नराः दृष्ट्वा संभ्रमकारि वस्तु सहसा ऐ ऐ इति व्याहृतम् येनाकूतवशादपीह वरदे बिन्दुं विनाप्यक्षरं तस्यापि ध्रुवमेव देवि तरसा जाते तवानुग्रहे वाच सूक्ति सुधारस द्रवमुचो निर्यान्ति वक्त्रोदराल् यन्नित्ये तव कामराजमपरं मन्द्राक्षरं निष्कलं तत् सारस्वतमित्यवैति विरलः कश्चित् बुधश्चेत् भुवि आज्ञानं प्रतिपर्व सत्यतपसो यत् कीर्तयन्तो द्विजाः प्रारम्भे प्रणवास्पद प्रणयिनीं नीत्वोच्चरन्ति स्फुटम् यत् सद्यो वचसां प्रवृत्तिकरणे दृष्टप्रभावं बुधैः तार्तीयं तदहं नमामि मनसा त्वद्बीजमिन्दुप्रभम् अस्तौर्वोऽपि सरस्वतीम् अनुगतो जाड्याम्बुविच्छित्तये गौशब्दो गिरिवर्तते स नियतं योगं विना सिद्धिदः एकैकं तव देवी बीजमनघं सव्यञ्जनाव्यञ्जनं कूटस्थं यदि वा पृथक्
क्रमगतं यद्वास्थितं व्युत्क्रमात् यं यं काममपेक्ष्य येन विधिना केनापि वा चिन्तितं जप्तं वा सबलीकरोति तरसा तं तं समस्तं नृणाम् वामे पुस्तकधारिणीं अभयदाम् साक्षस्रजं दक्षिणे भक्तेभ्यो वरदान पेशलकरां कर्पूरकुन्दोज्ज्वलाम् उज्जृम्भाम्बुजपत्रकान्ति नयनस्निग्ध प्रभालोकिनीं ये त्वामम्ब न शीलयन्ति मनसा तेषां कवित्वं कुतः ये त्वां पाण्डरपुण्डरीकपटल स्पष्टाभिराम प्रभां सिञ्जन्तीं अमृतद्रवैरिव शिरो ध्यायन्ति मूर्ध्नि स्थिताम् अश्रान्तं विकचस्फुटाक्षरपदा निर्याति वक्त्रोदरात् तेषां भारती भारती सुरसरित् कल्लोललोलोर्मिवत् ये सिन्दूरपरागपुञ्जपिहितां त्वत्तेजसा द्यामि मामुर्वीं चापि विलीनयावकरस प्रस्तारमग्नामिव पश्यन्ति क्षणमप्यनन्यमनसस्तेषाम् अनङ्गज्वर क्लान्ताः त्रस्तकुरङ्गशाबकदृशो वश्या भवन्ति ध्रुवम् चञ्जल्काञ्जनकुण्डलाङ्गदधराम् आबद्धकाञ्जीश्रजम् ये त्वां चेतसि तल्गते क्षणमपि ध्यायन्ति कृत्वा स्थिरां तेषां वेश्मसु विभ्रमादहरः स्फारी भवन्त्यश्चिरम् माद्यत्कुञ्जरकर्णताळतरलः स्थैर्यं भजन्ते श्रेयः आर्भट्या शशिखण्डमण्डितजडाजूडानृमुण्डस्रजं बन्धूक प्रसवारुणाम्बरधरां प्रेतासनाध्यासिनीं त्वां ध्यायन्ति च
चतुर्भुजां त्रिनयनां आपीनतुंगस्तनीं मध्ये निम्नवलित्रयांगिततनुं त्वद्रूप संवित्तये जातोप्यल्पपरिच्छदे क्षितिभुजां सामान्यमात्रे कुले निःशेषावनि चक्रवर्तिपदवीं लब्ध्वा प्रतापोन्नतः यद्विद्याधरवृन्दवन्दितपद श्रीवत्सराजो भवत् देवी त्वच्चरणाम्बुजप्रणतिजः सोऽयं प्रसादोदयः चण्डी त्वच्चरणाम्बुजार्चनकृते बिल्वीदलोल्लुण्ठन त्रुट्यत्कण्डककोटिभिः परिचयम् येषां न जग्मुः कराः ते दण्डाङ्गुशचक्रचापकुलिश श्रीवत्समत्स्याङ्गितैर्जायन्ते पृथिवीभुज कथमिवाम्भोजप्रभैः पाणिभिः विप्राः क्षोणिभुजो विशस्तदितरे क्षीराज्यमध्वासवैस्त्वां देवी त्रिपुरे परावरमयीं सन्दर्प्य पूजाविधौ यां यां प्रार्थयते मनः स्थिरतया ते शान्त एते ध्रुवं तां तां सिद्धिमवाप्नुवन्ति तरसा विघ्नैरविघ्नीकृताः शब्दानां जननी त्वमत्र भुवने वाग्वादिनीत्युच्यसे त्वत्तः केशव वासव प्रभृतयोऽप्याविर्भवन्ति ध्रुवं लीयन्ते खलु यत्र कल्पविरमे ब्रह्मादयस्तेऽप्यमे सत्त्वं काचिदचिन्त्यरूपमहिमा शक्तिः परा गीयसे देवानां त्रितयं त्रयीहूतभुजां शक्तित्रयं त्रिस्वरास्त्रैलोक्यं त्रिपदी त्रिपुष्करमधो त्रिब्रह्म वर्णास्त्रय यत्किञ्चिज्जगति त्रिधा नियमितं वस्तु त्रिवर्गात्मकं तत्सर्वं त्रिपुरेति नाम भगवत्यन्वेति ते तत्त्वतः लक्ष्मीं राजकुले जयां रणमुखे क्षेमङ्करी मध्वनि
क्रव्यादद्विपसर्पभाजि शबरीं कांतार दुर्गे गिरौ भूत प्रेत पिशाच जंभक भये स्मृत्वा महाभैरवीं व्यामोहे त्रिपुरां तरन्ति विपदस्तारांच तोयप्लवे माया कुंडलिनी क्रिया मधुमती काली कला मालिनी मातंगी विजया जया भगवती देवी शिवा शांभवी शक्ति शंकरवल्लभा त्रिनयना वाग्वादिनी भैरवी ह्रिंकारी त्रिपुरा परावरमयी माता कुमारीत्यसी आई पल्लवितैः परस्परयुतैः द्विद्विक्रमादक्षरैः काद्यैः क्षांतगतैः स्वरादिभिरध क्षांतैश्च तैः सस्वरैः नामानि त्रिपुरे भवन्ति घलुयान्यत्यन्तगुह्यानि ते तेभ्यो भैरवपत्नी विंशतिसहस्रेभ्यः परेभ्यो नमः बोधौ निपुणं बुधैः स्तुतिरियं कृत्वा मनस्तद्गतं भारत्यास्त्रिपुरेत्यनन्यमनसो यत्राद्यवृत्ते स्फुटम् एकद्वित्रिपदक्रमेण कथितस्तत्पादसङ्ख्याक्षरैः मन्त्रोद्धारविधिर्विशेषसहितः सत्सम्प्रदायान्वितः सावद्यं निरवद्यमस्तु यदि वा किं वानया चिन्तया नूनं स्तोत्रमिदं पठिष्यति जनो यस्यास्ति भक्तिस्त्वयि सञ्जिन्द्यापि लघुत्वमात्मनि दृढम् सञ्जायमानं हठात् त्वद्भक्त्या मुखरीकृतेन रचितं यस्मान्मयापि ध्रुवम्।